व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदया सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य युको यणचि इति सूत्रस्य यत् अवशिष्टं भाष्यं तस्य अथ च वान्तोयि प्रत्यय इति सूत्रस्य व्याख्यानं वर्तते। पूर्वदिने विचारः सञ्जातः यत् अत्र इको यणचि सूत्र विचार परंपरायाम् अत्र उक्तं वर्तते यत् इग्रहण विषय इति सूत्रे इग्रहणस्य का आवश्यकता इति चिन्तितमासीत्। तत्र इग्रहणस्य विषये अग्निचित् इत्यत्र ची घटकस्य तत्र अत्र दकारस्यापि स्यात्, केवलम् एवं स्यात् यण् भवति अचि परे एवं सूत्रस्य अर्थः स्यात्। अत्र अग्निचित् अत्र इत्यत्र अत्र इति अकारः वर्तते अच परे, तदा अत्र दकारस्य स्थाने यण् स्यात्। अतः अत्र ग्रहणं करणीयम् इत्युक्तं वर्तते। तदा भाष्यकारः कथितवान् अत्र एतस्य जस्त्वं बाधकः भविष्यति, तो जत्वं बाधकं भविष्यति इति कृत्वा अत्र यणं प्रबाध्यत्र जस्त्वं स्यात्। अतः इकः ग्रहणस्य प्रयोजनम् एतत् न भवितुम् अर्हति। तदा तस्य उपरि कथितम् अत्र जस्त्वं न सिद्धं यणमत्र पश्य, अर्थात् असिद्धम् अत्र जस्त्वं तस्य असिद्धत्वात् यणादेशः प्राप्नोति। यतोहि जस् विधायकं यत् सूत्रं तद् वर्तते अष्टमाध्यायस्य, युको यणे सूत्रं षष्ठाध्यायस्य वर्तते। अतः पूर्वत्र सिद्धम् इति व्यवस्थया तत्र जस्त्व विधायकस्य शास्त्रस्य असिद्धत्वात् अत्र यण् भविष्यति ग्रहणस्य प्रयोजनं तत्र, अतएव इग्रहणम् अत्र कृतं वर्तते। किन्तु यश्च अपदान्तः हल् अचश्च पूर्वः तस्य प्राप्नोति, यथा पचति इत्यत्र अत्रापि स्यात् पच अति इत्यत्र चकारस्य अत्र पदान्तः चकारः नास्ति, अपदान्तः वर्तते, तस्य यणादेशः स्यात् तत्र। अतः इग्रहणं करणीयं। तदा उच्यते दीर्घस्य यण्, दीर्घस्य यणादेशं वक्ष्यामि। यद् तद् दीर्घग्रहणं कर्तव्यम् उच्यते न कर्तव्यम्। अत्र दीर्घस्य अत्र अनुवृत्तिर्भवति। कस्मात् सूत्रात् अनुवृत्तिर्भवति उच्यते दीर्घात् पदान्ताद्वा इति सूत्रद्वयं पूर्वं पठितं। तो दीर्घात् इति सूत्रात् तत्र दीर्घस्य अनुवृत्तिर्भवति। यद्यपि तत्र पंचमी निर्दिष्टं वर्तते, अतः पंचमी निर्दिष्ट दीर्घात् इत्यस्य सम्बन्धः कथं भवितुमर्हेत् इति प्रश्नः जायते। यतोहि अत्र तु षष्ठी निर्दिष्टस्य प्रयोजनं वर्तते। तत्र यण् तस्य स्थाने यण् स्यात् इत्येव रूपेण उच्यते। अचि इति एषा सप्तमी वर्तते, दीर्घात् इति पंचमी, तो पंचम्याः षष्ठीं प्रकल्पयिष्यति।
तस्मिन् दृष्टे पूर्वस्य इति सूत्रेण अत्र उक्तम्। तात्पर्यं किमस्ति, एवमेव नास्ति यत्र सर्वत्र सप्तम्याः यत्र उभयनिर्देश सप्तम्याः अपि निर्देशः वर्तते अथ च पंचम्याः अपि निर्देशः वर्तते। तर्हि उभयनिर्देशे पंचमी निर्देशो बलीयान् इति परिभाषा वर्तते। तेन पंचमी निर्देशस्य बलीयत्वं भवति। तथापि क्वचित् सप्तमी अपि पंचमीं षष्ठ्यन्तत्वेन प्रकल्पयति। यथा अत्र दीर्घात् इत्यत्र पंचमी वर्तते, अचि इत्यत्र सप्तमी वर्तते। तो सप्तम्याः प्राबल्यात् षष्ठ्याः आवश्यकस्य सत्वात् अत्र पंचम्याः षष्ठी प्रकल्पत्वं भवति सप्तमी निर्देशेन। एवमेव अत्र कार्यं स्यात्। तेन दीर्घस्य इकः अत्र यण् स्यात्, इक ग्रहणस्य आवश्यकता नास्ति इति कथनस्य प्रयोजनं वर्तते। तदा उच्यते भवतु नाम दीर्घस्य ग्रहणं यदा अस्माभिः क्रियते तत्र यः इक दीर्घः वर्तते तस्यैव स्थाने स्यात्। यथा कुमारी अत्र ब्रह्मबन्धु अर्थम अत्र तु भवितुमर्हेत्, किन्तु दध्यत्र मध्वत्र इत्यत्र न भवितुमर्हेत्। तदा उच्यते ह्रस्वः इति प्रवृत्तम्, अर्थात् स्वस्य ग्रहणमेव प्रकृतम् अनुवर्तते। कस्मात् ह्रस्वग्रहणस्य अत्र अनुवृत्तिर्भवति? तदा उच्यते ह्रस्वस्य पिति कृति तुक् इत्यस्मात् सूत्रात् ह्रस्वस्यापि अनुवृत्तिर्भवति। तेन किं स्यात्? दीर्घस्य ह्रस्वस्य च इकः दीर्घः भवति, अचि परि एव रूपेण स्यात्। नहीं, दीर्घस्य भवति अथ च ह्रस्वस्यापि भवति। ग्रहणं न करणीयं। दीर्घात् इत्युक्ते दीर्घस्य स्थितिः अचि एव वर्तते। एवमेव ह्रस्वस्यापि स्थितिः अचि एव वर्तते। अतः स्वयमेव अत्र स्थान निर्देशत्वात् इकारस्य स्थाने ईकारस्य स्थाने च य भवति, ऊकारस्य स्थाने व इति स्यात्। एवमेव रि इत्यस्य स्थाने री इत्यस्य स्थाने रेफस्य तत्र स्थितिः स्यात्। अथ च लृ इत्यस्थाने लकारस्य तत्र विधानं स्यात्। तत्र न कश्चन दोषः ग्रहणं विनापि इति कथनस्य आशयः। तत्र उच्यते यदि तदनुवर्तते दीर्घात् पदान्तात् वा ह्रस्वस्य इति ह्रस्वादपि पदान्तात् विकल्पेन प्राप्नोति इति अत्र प्रसंगः स्यात्। उच्यते अत्र न दोषः। संबन्धवृत्त्या अत्र संबन्धम् अनुवर्तिष्यते। ह्रस्वस्य पिति कृति तुक्, अत्र किं स्यात्? ह्रस्वस्य पिति तुक् संहितायां छे च इति सूत्रत्रयम् अत्र अनुवर्तनीयम्। तेन संहितायाम् इत्यनुवृत्तौ ह्रस्वस्य पिति कृति तुक् इत्यस्यापि छे च इत्यस्यापि अनुवृत्तिर्भवति। तदा ह्रस्वस्य पिति कृति तुक् आङ्मोङ्गोश्च अत्रापि ह्रस्वस्य पिति तुक् इत्यस्य सम्बन्धः भवति। दीर्घात् पदान्ताद् वा इत्यत्रापि ह्रस्वस्य पिति इत्यस्य सम्बन्धः भवति। किन्तु यदा इको यणच् इत्यत्र ह्रस्वस्य इत्यस्य अनुवृत्तिर्भवति तदा प्रीति कृति तुक् इत्येषाम् अत्र निवृत्ति भवति। अर्थात् इको यणच् इति सूत्रे केवलं ह्रस्वस्यैव अत्र अनुवृत्तिर्भवति, अन्यस्य न भवति। एवमेव दीर्घात् पदान्ताद् वा इति केवलं दीर्घात् इत्यस्यैव अनुवृत्तिर्भवति, पदान्तात् इत्यस्य अनुवृत्तिर्न भवति। तेन पदान्तस्य अपदान्तस्य सर्वस्य अत्र यणः प्राप्तिः भवति। अग्रे तावत् उच्यते यत् यदा एवं भवान् कथयति तदा चयनं चायकः लवनं लावकः अत्र तु प्राप्नोति, किन्तु अयादयः अत्र बाधकः भविष्यन्ति। गच्छि इति शब्दः वर्तते, ची इति धातु अण् तत्र ल्युट् प्रत्ययः, एवं ची चयने इति धातुः डबुल् प्रत्ययः। तथैव अत्र लवनं लावकः इत्यत्रापि अत्र यणः अपि प्राप्तिः भवति। यतोहि अत्र दीर्घः भवति चे, यदा गुणः भवति तत्र चे इति भवति, लु इत्यत्र लो इति भवति। तत्र दीर्घः भवति तर्हि दीर्घस्य तत्र स्वतस्य स्थाने अत्र तत्र यण् स्यात्। तदा उच्यते अत्र न दोषः। अयादयः अत्र बाधकः भविष्यन्ति। अर्थात् एचो यवावः इति सूत्रम् इको इति सूत्रं परत्वात् प्रबाध्य अत्र भविष्यति।
तर्हि अत्र प्राप्नोति खट्वेन्द्रः मालेन्द्रः खट्वैलकः मालैकः अत्र प्राप्नोति उच्यते अत्रापि न दोषः गुणवृद्धि बाध्यम गुणवृद्धि यत्र बाधिके भविष्यतः तर्हि इदं प्रयोजनम् इको एणचि यणेव यथा स्यात् यद अन्यत् प्राप्नोति तन्मा भूत् इति तत्र स्वरूपं स्यात् तर्हि प्रश्नः भवति किं च अन्यत् प्राप्नोति उच्यते शाकलम् अर्थात् शाकल कार्यं प्राप्नोति किं शाकलं कार्यं प्राप्नोति सित नित्य समासयो शाकल प्रतिषेधं चोदयिष्यति अर्थात् इग्रहणम् अंतरेणापि इकः यणि सिद्धे पुनः इग्रहणं शाकल यणादेशयोः एक विषयत्वाद् विकल्पितयोः व्यवस्थित विभाषार्थम् अत्र ग्रहणं करणीयम् इको सवर्णे साकल्य ह्रस्वस्य इत्यत्र ह्रस्व विषये अत्र शाकल कथनं वर्तते तेन सित नित्य समासयोः यणादेशे भवति अन्यत्र तु उभयं भवति इति तात्पर्यम् एतद् विषये कश्चन एकदेशी अत्र समाधानं वदति यणादेशः प्लुतपूर्वस्य च यणादेशः प्लुतपूर्वस्य च इति वक्तव्यम् अर्थात् यणादेशः तत्रैव भवति यत्र तस्मात् इकः प्लुत भवेत् यणादेशः प्लुतपूर्वस्य इति वक्तव्यं यथा अग्ना इ इन्द्रम् अत्र वर्तते तो अग्ना इत्यत्र प्लुत विधानं वर्तते अनन्तरम् इ इति वर्तते अनन्तरम् इन्द्रम् इति वर्तते अग्ना इ इन्द्रम् अत्र इ घटकः यः इक् वर्तते ततः पूर्वम् अग्ना इत्यत्र यः आकारः सः प्लुत वर्तते तत्र यणि सति अग्ना इन्द्रम् अग्ना इन्द्रम् इति भवति एवं पटो उदकं पटाउ उदकम् इति भवति अत्रापि तथैव स्यात् एवं पटा उदकं पटा उदकम् अग्ना इ आशा अग्ना याशा पटा उ आशा पटा वाशा इत्येवं रूपेण अत्र एतानि उदाहरणानि एतस्य भवितुमर्हन्ति प्रश्नः भवति किं पुनः कारणं न सिद्ध्यति तदा उच्यते तस्य असिद्धस्य तात्पर्य असिद्धः प्लुतः प्लुत विकारौ इमौ प्लुतः तत्र असिद्धः भवति प्लुतस्य असिद्धत्वात् तत्र न भवितुमर्हति प्रयोगः वस्तुतः वर्तते अग्ने इन्द्रम् इति वर्तते किन्तु अत्र एचोप्रगृह्यस्य इति सूत्रेण अग्ने इत्यत्र यः पूर्वभागः गुणा घटकः आकारः तस्य अर्धस्य मात्रायाः अत्र आकारः आदेशः भवति स च प्लुतः भवति इति एचोप्रगृह्य इति सूत्रस्य तात्पर्यं वर्तते तेन अग्ना इ इन्द्रं पटा उ उदकम् इति भवति अनंत अत्र वैकल्पिकः अत्र यणादेशे शशि अग्ना इ इन्द्रम् अग्ना इ इन्द्रम् एवं रूपेण तत्र स्वरूपं स्यात् तत्र एतस्य विषये तथा उक्तं वर्तते उत्तरस्य जो अर्धभागस्य केवलम् इ इति भवति उ इति भवति अतः एतत् उदाहरणं वक्तुं शक्यते अत्र भाष्यकारः समादधाति असिद्धः प्लुतः प्लुत विकारौ इमौ इति भवान् वदति तत् शोभनं नास्ति कथं सिद्धः प्लुतः स्वरसन्धिषु स्वरसन्धि विषये प्लुतः सिद्धः भवति प्रश्नः भवति कथं ज्ञायते यत् स्वरसन्धि विषये प्लुतः सिद्धः भवति तदा उच्यते यदं प्लुत प्रगृह्य अच नित्यम् इति सूत्रं यत् प्लुतस्य प्रकृतिभावं शास्ति तद् ज्ञापयति आचार्यः सिद्धः प्लुतः स्वरसन्धिषु तात्पर्यम् इदं वर्तते यत् अग्ने इन्द्रं पटो उदकम् इत्यत्र एचो प्रगृह्यस्य इति सूत्रेण यः पूर्वभागस्य प्लुत विधानम् उत्तरभागस्य इ विधानं पटा अग्ना इ इन्द्रम् इत्यत्र पटो उदकम् इत्यत्र अत्र पूर्वभागस्य अत्र दीर्घ विधानं प्लुत विधानं च प्लुत विधानम् उत्तरभागस्य उकार विधानं यत् कृतं वर्तते अतः यतो हि एतत् प्लुत विधानं वर्तते तत् अष्टमाध्यायस्य वर्तते एतच्च यद् विधानं वर्तते तत्र यण विधानं तत् वर्तते षष्ठाध्यायस्य अतः पूर्वत्र सिद्धम् इति सूत्रेण तस्य असिद्धत्वात् अत्र प्लुतः एव न स्यात् कथं प्लुत पूर्वस्य यणादेशः इति भवान् वदति इति विषये तत्र उच्यते
सिद्धा प्लुतः स्वरसन्धिषु स्वरसन्धिविषये प्लुतः सिद्धा भवति तत्र प्रमाणं वर्तते प्लुत प्रक्रिया च नित्यं यत् प्लुतात् प्रगृह्यसंज्ञकाच्च अचि परे तस्य प्रकृतिभावः भवति। अत्र प्रकृतिभावः कथं भवति तत्र स्वरसन्धिवारणार्थं तो यदा प्लुतस्य असिद्धत्वात् प्लुत विषये स्वतः एव तत्र तादृशं स्वरूपं स्यात् अत्र प्रगृह्य विधान तत्र प्रकृतिभाव विधानस्य का आवश्यकता। तो अत्र यत् प्लुतस्य प्रकृतिभावं शास्ति तद् ज्ञापयति आचार्यः प्लुतः सिद्धः स्वरसन्धिषु स्वरसन्धि विषये प्लुतः सिद्धः भवति तत्र स्वरसन्धिः प्राप्नुयात् स न भवेत् इति कृत्वा तत्र प्रकृतिभावः क्रियते। कथं कृत्वा ज्ञापकम् इति प्रश्नः भवति। मुझे सतो हि कार्यण्या कार्येण भवितव्यं कार्येणि सतः एव कार्येण भवितव्यम् इदं तर्हि अत्र प्रयोजनं वर्तते। किं प्रयोजनं वर्तते दीर्घशाकल प्रतिषेधार्थं दीर्घत्वं शाकलं च मा भूत् दीर्घत्वं नाम आकाशसवर्णे दीर्घ इति दीर्घम् यतो हि अग्ना इ इन्द्रं पटा उ उदकम् इत्यत्र आकाशसवर्णे दीर्घ इति दीर्घस्य प्राप्तिः भवति। अथ च अत्रैको सवर्णे शाकलः ह्रस्वश्च इत्यनेन अत्र ह्रस्वः अपि प्राप्नोति तर्हि अत्र उभयस्य प्राप्तिर्वर्तते। तो अत्र दीर्घशाकल प्रतिषेधार्थम अत्र एतद् वर्तते कश्चन वदति चेत् तन्न समीचीनम्। कथम् एतदपि नास्ति प्रयोजनम् आरभ्यते प्लुतपूर्वस्य यणादेशः प्लुतपूर्वस्य यणादेशः इति आरभ्यते तयोर्वावचि संहितायाम् इति तदेव शाकल प्रतिषेधार्थं भविष्यति। अतः एतत् कथनीयं तदा उच्यते तन्न वक्तव्यं भवति। कथं तन्न वक्तव्यं भवति उच्यते यत् तत्र प्लुतपूर्वस्य यणादेशः यथा तयोर्वावचि संहितायाम् इत्यत्र तदेव शाकल दीर्घशाकल प्रतिषेधार्थं भविष्यति तन्न वक्तव्यं भविष्यति यदा अत्र एवं उच्यते तदा उच्यते ननु च तस्मिन्नपि उच्यमाने इदं न वक्तव्यं भवति। अर्थात् दीर्घशाकल प्रतिषेधार्थम् इति कथन तत्र इदं तत्र वर्तते तथापि अत्र इदं न वक्तव्यं भवति यत् दीर्घशाकल प्रतिषेधार्थम् इति। तदा उच्यते अवश्यम् इदं वक्तव्यं यौ प्लुतपूर्वौ इदुदुतौ अप्लुत विकारौ तदर्थम् अर्थात एवं भूतौ यत प्लुतपूर्वौ इदुतौ यत अप्लुतपूर्वौ विकारौ तदर्थमेतस्यात् कुत्र भो इह अत्र किमस्ति भो इति संबोधने तत्र प्लुत कार्यं वर्तते इ इति विकल्पार्थे यह इति तत्र प्रयोगः वर्तते अत्र इह इति अव्ययपदमपि भवति। तो भो इह इत्यत्र प्लुतपूर्वत्वं तु वर्तते किन्तु यथा अत्र पूर्वसूत्रेण अर्थात् एच प्रगृह्य इत्यादि सूत्रेण यत् कार्यं जातं तन्नास्ति अत्र तु भवितुमर्हति। तदर्थम् अत्र वक्तव्यं दीर्घशाकल प्रतिषेधार्थं गुणादेशः प्लुतपूर्वस्य इति वक्तव्यं भवति। तदा उच्यते भो इन्द्रं भो इन्द्रं भो इह भो इहि एवं रूपेण अत्र विचारः भवति। तदा उच्यते यदि तर्हि अस्य निबन्धनमस्ति इदमेव वक्तव्यम् यदि तर्हि अस्य निबन्धनमस्ति चेत् एतत् कार्यम् आवश्यकं वर्तते चेत् तर्हि तदेव कथनीयं यत् आवश्यकं वर्तते। एतद् विषये उच्यते अत्र तर्हि निबन्धनमस्ति इदमेव वक्तव्यम् उच्यते तन्न वक्तव्यम्। कथं न वक्तव्यं तदपि अवश्यं स्वरार्थं वक्तव्यम् तद् यद् वक्तव्यं तदपि स्वरार्थं वक्तव्यम्।
स्वरकार्यं यथा स्यात्। किं स्वरकार्यं वर्तते यस्य आवश्यकता वर्तते तत् उच्यते अनेन हि सति उदात्त स्वरितयोर्यणः स्वरितोनुनासिकस्य इति सूत्रं वर्तते। स्वरितोनुदात्तस्य क्षम्यताम् उदात्त स्वरितोर्यणः स्वरितोनुदात्तस्य यदा यण स्यात् तदा उदात्त स्वरितयोः यणः स्वरितोनुदात्त स्वरविधानं प्रसज्येत। तेन पुनः सत् असिद्धत्वान्न भविष्यति। अतः स्वरार्थं तत्र यणादेशः वक्तव्यः इति समाहितवान्। उच्यते यदि तर्हि तस्य निबन्धनम् अस्ति तदेव वक्तव्यम् इदं न वक्तव्यम् इति भवान् कथितवान्। तर्हि अत्र यदुक्तं ननु चोक्तम् इदम् अवश्यं वक्तव्यं यौ प्लुत पूर्वौ इदुतौ अप्लुत विकारौ तदर्थं भो इ इन्द्रं भो इ तर्हि किं करणीयम्। उच्यते एतस्य समाधानं तु स्वतः स्यात्। कथं समाधानं स्वतः भवितुमर्हेत्। उच्यते छान्दसत्वात्। एते प्रयोगाः छान्दसाः वर्तन्ते। तो छान्दसत्वात् एतेषां समाधानं भवितुमर्हति। कथं छान्दसत्वात् समाधानं भवितुमर्हेत्। उच्यते तद्भाष्यकारेण उक्तं दृष्टानुविधिश्छन्दसि भवति। छन्दसि यादृशः प्रयोगः वर्तते तस्य साधुत्व विधानार्थं तादृशमेव तत्र प्रकल्पनं भवति तत्र कार्यस्य साधनस्य। अतः अत्रापि तथैव करणीयं। तेन छान्दसत्वात् अत्र यणादेशः भवति न कश्चन दोषः। यत्तर्हि न छान्दसं भोयि इन्द्र भोयि इह सामगायति अत्र किं स्यात्। यः छान्दसः प्रयोगः नास्ति तत्र भो इ इन्द्रं भो अत्र तु नहीं क्षम्यतां तत्र यतोहि पूर्वः यः प्रयोगः आगतः आसीत् यत् अग्ना इ इन्द्रं पटा उ उदकम् इत्यत्र। तो अत्र तु छान्दस प्रयोगः वर्तते जो प्रगृह्य अत्र कार्यं भवति। किन्तु भो इ इन्द्रं भो इह इत्यत्र अत्र तु छान्दसं स्वरूपं न स्वयमेव समाधानं तत्र कथं भविष्यति। अथवा भो इ इन्द्रम् इत्यत्र वर्तते तत्र कथं समाधानं स्यात्। तदा उच्यते यत्तर्हि न छान्दसं भो इ इन्द्र भो इह अत्र किं स्यात्। तदा उच्यते एषोऽपि छन्दसि दृष्टस्य अनुप्रयोगः क्रियते। एषोऽपि छन्दसि दृष्टस्य तादृशः अनुप्रयोगः क्रियते। अतः एतदर्थम् अत्र वर्तते। तो एवं रीत्या एतस्य सूत्रस्य व्याख्यानं वर्तते। अत्र यानि वार्तिकानि व्याख्यातानि पूर्वं तानि वार्तिकानि यतो श्लोकरूपेण तानि पठितानि सन्ति। तो सा कारिका अत्र वार्तिकानाम् अत्र दत्ता वर्तते। जस्त्वं न सिद्धं यणमत्र पश्य यश्चापदान्तो हलचश्च पूर्वः दीर्घस्य यण ह्रस्व इति प्रवृत्तं संबंधवृत्त्या गुणवृद्धिवाद्यं नित्ये च यः शाकलभाक् समासे तदर्थमेतद् भगवांश्चकार सामर्थ्ययोगान्नहि किञ्चिदस्मिन् पश्यामि शास्त्रे यदनर्थकं स्यात्। तात्पर्यं वर्तते यत् भगवता पाणिनिना यत् किमपि सूत्रे लिखितं तत् किमपि अनर्थकं नास्ति। एकग्रहणस्यापि तत्र तात्पर्यं वर्तते। तदर्थम् अत्र यत्र भो इन्द्रम् इत्यत्र भो इह इत्यत्र यणविधानार्थं तस्य आवश्यकता वर्तते एव। तत्र छान्दसत्वात् तेषां स्वरूपं न भवितुमर्हति। अतः अत्र इग्रहणं करणीयम् इत्येव तात्पर्यं सामान्यरूपेण एतस्य सिद्ध्यति। अस्तु तावत्। अनन्तरम् अत्र सामर्थ्ययोगान्नहि किञ्चिदत्र पश्यामि शास्त्रे यदनर्थकं स्यात् इति विषये कैयटस्य अथ च नागेशस्यापि तत्र कश्चन विचारः वर्तते। सामर्थ्ययोगात् इत्यस्य व्याख्यानं विदधाति तत्र कैयटः कथयति सामर्थ्ययोगात् अर्थात् शास्त्र सामर्थ्यात्।
सूत्रार्थ व्यवस्थापनात् न किंचित अर्थात पदमात्रमपि इह अनर्थकम न स्यात्। अत्र पदमात्रमपि इति इत्यस्य व्याख्यानं नागेशः विदधाति। यत्र तु प्रत्याख्यायते तत्र स्पष्ट प्रतिपद्यादेव प्रयोजनम्। अर्थात यत्र पदस्य प्रत्याख्यानं वर्तते तर्हि भवान् कथं कथयति यत् एतस्य किमपि अनर्थकत्वं नास्ति, पदमात्रस्यापि अनर्थकत्वं नास्ति भवान् वदति। तदा उच्यते यत्र तु प्रत्याखे तत्र स्पष्ट प्रतिपत्त्याद्येव प्रयोजनम्। अर्थात स्पष्टतया ज्ञान कारणाय तस्य प्रयोगः भवति। प्रत्याख्यानं तु तत्सामर्थ्याश्रयणेन शुष्कतर्कैः विरुद्धकल्पनाकरणाभावाय दृष्टव्यम्। प्रत्याख्यानस्य तात्पर्यं तत्सामर्थ्याश्रयणेन अर्थात तत्र सामर्थ्याश्रयणेन शुष्कतर्कैः विरुद्धकल्पनाकरणाभावाय तत्र तादृशं स्वरूपम्। अतः प्रत्याख्यानमपि तस्य प्रत्याख्यानं न भवति इति भाष्यकारः लण् इति सूत्रेऽपि प्रतिपादितं यत् वर्णेनाप्यनर्थकेन न भवितव्यं किम एता सूत्रेण इति कथितवान् भाष्यकारः पूर्वमेव। अतः प्रत्याख्यानस्य प्रयोजनम् एतदेव। एवं रीत्यापि विचारः भवितुमर्हति सरलरीत्या, किन्तु तया रीत्या तस्य सूत्रस्य सर्वथा अनर्थकत्वं भवति इति न कल्पनीयम् इत्यस्य आशयः। अस्तु तावत् वान्तोयि प्रत्यय इति सूत्रविषये पूर्वं काशिका ग्रन्थः अस्माभिः विचार्यते, अनन्तरं भाष्यदृष्ट्या विचारः भविष्यति। वान्तोयि प्रत्यये इति सूत्रे काशिकाकारः वदति यो अयम् एचः स्थाने वान्तादेशः ओकारस्य अव औकारस्य अव स यकारादौ प्रत्यये परतः भवति इति काशिकाकारः वदति। अत्र एचो यवः यावः इति सूत्रात् एचः इति पदस्य अत्र अनुवृत्तिर्भवति। एवं वान्तः इति कथनेन वह अन्तः यस्य तथा भूतः आदेशः अब इति आव इति च वान्त इत्यनेन आयाति। तेन यः अयम् एचः स्थाने वान्तादेशः सः ओकारस्य अव भवति, औकारस्य आव भवति, स कुत्र भवति यकारादौ प्रत्यये परतः भवति। अत्र ई प्रत्यय इति लिखितं वर्तते। तो यस्मिन् विधिस्तदावल ग्रहणे इति परिभाषया अत्र तदादि भावः भवति। तेन यकारादौ प्रत्यये परे इति अर्थः तस्य जायते। प्रयोगः अत्र वर्तते। अत्र बाभ्रव्यः माण्डव्यः शङ्कव्यं दारु पिचव्यः कर्पासः नाभ्यो भृतः बभ्रू शब्दः वर्तते। तो बभ्रोः अपत्यं पुमान् इति विग्रहे अत्र गर्गादिभ्यो ञ इति सूत्रेण ञ प्रत्ययः तथैव माण्डव्यः इत्यत्रापि एवमेव तत्र अत्र वृद्ध्यादिकार्ये सति बाभ्रो य माण्डो य इत्यवस्थायां वान्तोयि प्रत्यय इति सूत्रेण अबादेशे बाभ्रव्यः माण्डव्यः इति भवति। अत्र शङ्कुशब्दात् अत्र यत् प्रत्ययः एकं सूत्रं वर्तते उगवादिभ्यो यत् इति सूत्रेण अत्र यत् प्रत्ययः। तेन अत्र आदिवृद्धिर्न भवति। गुणे सति शङ्को य इत्यवस्थायाम् अत्र गुणविधायकं सूत्रं वर्तते ओर् गुणः। इस सूत्रे अत्र गुणादेशः भवति। तेन शङ्को य इत्यवस्थायाम् अनेन अवादेशे शङ्कव्यं दारु एवं पिचु इति शब्दः। अत्रापि तेनैव सूत्रेण अत्र यत् प्रत्ययः। तेन पिचो य इत्यवस्थायाम् अवादेशे पिचव्यः नाभ्यः इत्यत्र नौ शब्दः। नौ इति शब्दात् तत्र यत् प्रत्यय नौवयोधर्म इत्यादि सूत्रेण अत्र यत् प्रत्यय कृते सति अत्र आवादेशे नाभ्यः ह्रदः इति भवति। नावातार्यः
नाभ्यः हृदः। अत्र प्रश्नः भवति वान्तो हि प्रत्यय इति सूत्रे वान्त इति कथम्? तदा उच्यते वान्त तत्र यकारादौ प्रत्यय परे इति कथम् उच्यते? वान्तः देशः भवति भवान् कथं वदति? तदा रायम् इच्छति रय्यति इति प्रयोगः वर्तते। अत्र क्यच् प्रत्ययः, तो रय्यो इत्यत्र यकारादिः प्रत्ययः भवति, किन्तु अत्र किमस्ति? वान्तादेशः भवति। अतः रय् इत्यत्र किम् ऐ इति वर्तते, तत्र वान्तादेशः न भवितुमर्हति इति कृत्वा वान्तग्रहणस्य सत्त्वात् अत्र दोषः न भवति। यदा वान्तग्रहणं न क्रियते इ प्रत्यय इत्येव उच्यते, तदा एचो यावाः इति सूत्रेण यथा एचः इत्यस्य अनुवृत्तिर्भवति तथा अयादीनामपि अनुवृत्तिर् स्यात्। तेन रय्यति इत्यत्र ऐ इति रय्यति इति प्रयोगः स्यात्, रय्यति इति प्रयोगः न भवितुमर्हति। एवं यकारादौ प्रत्यय इति कथम्? तो गोभ्यां नौभ्याम् अत्र प्रत्ययभ्यां वर्तते, किन्तु अत्र भ्यां प्रत्ययः वर्तते, यकारादिः प्रत्ययः नास्ति, अतः अत्र न भवति। प्रत्यय इति किम्? तो गोयानं नौयानं, तो अत्र गोयानं नौयानम् इत्यत्र किमस्ति? यानम् इति तत्र समस्तशब्दः गोयानम् इति वर्तते, नौयानम् इत्यत्र वर्तते। अत्र यान घटकः यः यकारः सः प्रत्ययस्य नास्ति इति कृत्वा प्रत्ययग्रहणं न चेत् क्रियते। अत्रापि अवादेशः स्यात्, तेन गव्यायनं नाव्यायनम् इति प्रयोगः स्यात्, तादृशः प्रयोगः न भवेत् इति कृत्वा अत्र प्रत्यय इति ग्रहणं वर्तते। अग्रे तावत् अत्र वार्तिकद्वयम् गोर्युतौ छन्दस्युपसंख्यानम् इति एकं वार्तिकं वर्तते। गो शब्दस्य यूति शब्दे परे छन्दस्य विषये वान्तादेशः भवति। गो घटकस्य ओकारस्य छन्दस्य विषये अत्र अवादेशे तत्र गव्यूतिः इति भवति। आनो मित्रा वरुणा घृतैर्गव्यूति मुक्षितम् इति वैदिकप्रयोगः अत्र दत्तः वर्तते। छन्दसि किम्? अर्थात् यदा छन्दसि अत्र एवं प्रयोगः न भवति तर्हि गोयूतिः इत्येव भवति। अध्वपरिमाणे च गोयुतौ परतः वान्तादेशः वक्तव्यः, गव्यूतिमात्रम् अध्वानं गतः। अत्र यद्यपि छन्दसि विषये एव गव्यूतिः भवति, किन्तु यदा गव्यूति इति शब्देन मार्गस्य परिमाणं कथनीयं भवेत्, तदा तत्रापि अवादेशः भवितुमर्हति इति अध्वपरिमाणे च इति सूत्रस्य तात्पर्यम्। तेन गव्यूतिः इति भवति क्रोशद्वयम् इति तस्य अर्थः जायते। एवं रूपेण काशिकाग्रन्थे एतस्य सूत्रस्य व्याख्यानं वर्तते। अधुना वयं पश्यामः भाष्यग्रन्थं। भाष्यकारः कीदृशम् एतस्य समाधानं वदति। भाष्यकारः तत्र वार्तिकं पठति। वान्तादेशे स्थाने निर्देशः। सामान्येन वान्तादेशः न भवति, स्थाननिर्देशः तत्र करणीयः। वान्तादेशः स्थाननिर्देशः कर्तव्यः। ओकारस्य ओकारौकारयोरिति वक्तव्यम्, अर्थात् ओकारस्य अवि इति औकारस्य आवि इति। एवं रूपेण स्थाननिर्देशः करणीयः। तेन किं स्यात्? यदा स्थाननिर्देशः क्रियते तर्हि एकारस्य ऐकारस्य न भविष्यति। अन्यथा यदा एतादृशः निर्देशः न क्रियते तदा एचः इत्यस्य अनुवृत्तेः सत्त्वात् यथा ओकारस्य अवादेशः औकारस्य आवादेशः भवति तथैव ए इत्यस्य स्थाने ऐ इत्यस्य स्थाने अपि वान्तादेशः भवितुमर्हेत्। एतदर्थं तत्र स्थानिनः निर्देशः करणीयः। यत् ओकारस्य औकारस्य स्थाने वान्तादेशः भवति, एकारस्य ऐकारस्य स्थाने न भवति। एवं रूपेण अत्र चिन्तितं। प्रश्नः भवति स तर्हि वक्तव्यः, अर्थात् वान्तो इ प्रत्यय इति सूत्रे एव तत्र ओकारौकारयोः वान्तो इ प्रत्यय एवं रूपेण सूत्रस्य रूपं भविष्यति। तदा यदा वक्तव्यः स्यात् तर्हि उच्यते न वक्तव्यः। तत्र सूत्रे तस्य कथनस्य आवश्यकता नास्ति। प्रश्नः भवति यदा सूत्रे नैव पठ्यते तर्हि कार्यं कथं स्यात्? उच्यते वान्तग्रहणं न करिष्यते, एचो इ प्रत्यये अयादयो भवन्ति इत्येव सिद्धः। एचः स्थाने
अवादयः भवन्ति ई प्रत्यये परे एतत् स्वरूपं यद् तेनैव सिद्धं स्यात्। तो यदि वान्त ग्रहणं न क्रियते चेयं जेयम् इत्यत्र प्राप्नोति। उच्यते तत्र दोषः नास्ति। तत्र कारणं किं भवति? यतो हि वान्तो हि प्रत्यय इत्यस्य अनन्तरम् अग्रे तावत् क्षय्यजय्यौ शक्यार्थे इति सूत्रं वर्तते। क्रय्यस्तदर्थे इति सूत्रं वर्तते। एतत् सूत्रं क्षय्यजय्यौ शक्यार्थे इति यतो हि प्रथमं सूत्रं वर्तते निपातन विधायकं, तेन एतत् नियमार्थं भविष्यति। कीदृशं नियमार्थं स्यात्? एकारैकारयोः अयादेशः यकारादि प्रत्यय परे चेत् तर्हि क्षिज्योरेव। यकारादौ प्रत्यये परे एकारैकारयोः चेत् अयादेशः तर्हि क्षिज्योरेव। अतः क्षि धातोः जी धातोः यः एकारः ऐकारः तस्यैव स्थाने स्यात्, अन्यस्य स्थाने न स्यात्। इत्येवम् अत्र नियमः करिष्यति। किं? क्षय्यजय्यौ शक्यार्थे इति सूत्रम्। तयोस्तर्हि शक्यार्थात् अन्यत्रापि प्राप्नोति। क्षेयं पापं जेयं पृष्लाय तत्रापि प्राप्नोति। तदा उच्यते केवलम् एकः एव नियमः न भवति। अपितु अत्र उभयतः नियमो विज्ञास्यते। क्षिज्योरेव एचः तयोश्च शक्यार्थे एव। एवं नियमद्वयम् अत्र स्यात्। तदा उच्यते यदा इत्थं भवान् वदति इहापि तर्हि नियमात् न प्राप्नोति लभ्यं पव्यम् इत्यत्र, अवश्य लाभ्यम् अवश्य पाव्यम् इत्यत्र। तदा उच्यते एवं नास्ति, तुल्यजातीयस्य नियमः भवति। प्रश्नः भवति कस्य तुल्यजातीयः? यथा जातीयकः छिज्यो रेच् तथा जातीयकस्य ग्रहणं करणीयम्। प्रश्नः भवति तर्हि छिज्यो रेचः कथं जातीयकः भवति? उच्यते एकारः। एवमपि रायम् इच्छति रय्यति, अत्रापि प्राप्नोति, अत्रापि रय् इत्यत्र एच वर्तते, एक अत्र ऐकारः वर्तते। तदा उच्यते रायिश्छान्दसः। रायिश्छान्दसः अर्थात् एतद् भाष्यवशात् भाषायां रय् शब्दः असाधुः इति कैयटः वदति। अर्थात् रय् इति पदस्य यः प्रयोगः भवति तत्र धनार्थे केवलं वेदे एव तस्य प्रयोगः भवति। लोके तादृश प्रयोगः न भवति। एतद् भाष्यवशात् भाषायां रय् शब्दः असाधुः। अर्थात रय् शब्दस्य लौकिक भाषायां प्रयोगः न कर्तुमर्हामः इति अत्र वदति। अथवा काशिकाकार तत्र कैयटः कथयति अथवा क्यच परः एव रायिश्छान्दसः इति व्याख्यायते। अर्थात सर्वत्र रय् शब्दः छान्दसः एव वर्तते एवं न, अभी तो क्यच परः यः रय् शब्दः अर्थात रायम् इच्छति रय्यत् इत्यत्र यः प्रयोगः तत्र सः छान्दसः। सामान्येन रय् इत्यस्य प्रयोगः भवितुम् अर्हति धनार्थे, तत्र न काचन हानिः इति तात्पर्यं वर्तते। अतः अत्र न कश्चन दोषः। अत्र रायिश्छान्दसः दृष्टान्तविच्छन्दस्य भवति, तेन छान्दसत्वात् तेषां समाधानं स्यात्। अत्र अनुवृत्तेः न कापि आवश्यकता। एवं रूपेण तस्य समाधानं जातम्। अग्रे तावत् वार्तिकद्वयं घोरयुतौ छन्दसि एवं अध्वपरिमाणे च गव्यूति इति विषये। घोरितौ छन्दसि उपसंख्यानं कर्तव्यम्। आनो मित्रा वरुणा घृतैर्गव्यूत मुक्षतम् गोयुतिम् इत्येव अन्यत्र। अर्थात सामान्य रूपेण छन्दसि विषये गव्यूतिः इति प्रयोगः भवति, अन्यत्र गोयूतिः इत्येव प्रयुज्यते, गव्यूतिः इति प्रयोगः न भवति। अग्रे तावत् भाष्यकारः कथयति अध्वपरिमाणे च
अध्वपरिमाणे विषयेपि गो शब्दस्य यः उकार तस्य स्थाने अवादेशः भवति यूति शब्दे परे यदा गब्यूति इति शब्दः अध्वपरिमाणस्य वाचकः भवेत् एवं रीत्या एतस्य बान्धवी प्रत्ययस्य सूत्रस्य भगवता भाष्यकारेण सम्यक्तया व्याख्यानं विहितम्। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।